श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। विश्वेश्वरं सम्ब्रह्मत्वं प्रणिपत्य गिरां गुरुं टीकां सुचरितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। रूप रस गन्ध स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह सद्ग बुद्धि सुख दुःखेच्छा देश प्रयत्न धर्माधर्म संस्काराः चतुर्विंशतिगुणाः इत्युक्तम्। अत्र रूपः रसः गन्धः स्पर्शः संख्या परिमाण पृथक्त्वं संयोगः विभागः परत्वम् अपरत्वं गुरुत्वं द्रवत्वं स्नेहत्वं शब्दः बुद्धिः सुखः सुखं दुःखम् इच्छा देशः प्रयत्नः धर्मः अधर्मः संस्कारः इति चतुर्विंशतिः गुणाः भवन्ति इति तत्र उक्तम्। एतत् विषये तु चतुर्विंशतिसङ्ख्याति यदा द्रव्यपदार्थः उक्तं तदेव अपेक्षाबुद्धिविशेषविषयत्वं भवति। अत्र गुणे गुणान् अङ्गीकारात् भवति। गुणम् इति तदा अत्र भवति किं गुणत्वं रूपादि चतुर्विंशति अन्यतमत्वव्याप्यम् इति भवति। अत्र दीपिकायां गुणं विभजते इत्युक्तं खलु। अत्र गुणम् इति किमर्थम् एकवचनं चतुर्विंशतिगुणाः इत्युक्ते गुणे गुणेषु एक्चुअली जातिः वर्तते। जाति एकवचनम् अत्र घटितं भवति। अतः गुणम् इति यदा जातिः भवति चेत् जनः पशुः इदानीम् एवं वदामः खलु तदेव जात्यां तु एकवचनः प्रचलति एव। तदेव गुणं विभजते रूपेति द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणः इति द्रव्यकर्म भिन्नत्वे सति द्रव्यकर्म भिन्नत्वे सति यद्यपि अत्र द्वयमपि मिलित्वा लिखितं यदि वदामः चेत् द्रव्यभिन्नत्वे सति कर्मभिन्नत्वे सति सामान्यवान् गुणः। सामान्यवान् इत्युक्ते सामान्यम् इत्युक्ते जातिः खलु। जातिः गुणे वर्तते। अतः गुणः सामान्यवान् भवति। किन्तु सामान्यवान् द्रव्यं कर्म अपि तत्रापि जातिः वर्तते। अतः एव तत्र अतिव्याप्तिकारणार्थं द्रव्य कर्म भिन्नत्वे सति सामान्यवान् गुणः इत्युक्तम्। अन्यदा गुणत्वजातिमान् वा इति लक्षणं स्वीकर्तुं शक्यते। तदा सामान्यवत्वं गुणानां लक्षणं खलु। गुणेषु सामान्यं वर्तते। गुणत्वजातिः अपि वर्तते सत्ताजातिः अपि वर्तते। द्रव्यकर्मगुणेषु सत्ताजातिः अपि वर्तते खलु। अतः तत् समन्वयः भवति। सामान्यवत्व कुत्र कुत्र वर्तते द्रव्येषु वर्तते कर्मण्यपि वर्तते। द्रव्यभिन्नत्वं कर्मभिन्नत्वम् इति वक्तव्यं भवति। द्रव्यकर्मभिन्नत्वे सति इति ग्रन्थकारेण उक्त्वा द्रव्यभिन्नत्वे सति कर्मभिन्नत्वे सति सामान्यवान् गुणः इति अस्माभिः ग्रहणीयं भवति। यतः द्रव्यकर्मभिन्नत्वम् इत्युच्यते चेत् किं तत्र किं बाधा का बाधा भवति इति चेत् उभयभेदः द्रव्यकर्मभिन्नत्वम् इत्युच्यते उभयभेदः भवितुम् अर्हति। उभयभेदः केवलान्वयी भवति। यतः उदाहरणानि पश्यामः चेत् घटपट उभयभेदः वर्तते खलु। घटं पटं च विहाय जगति सर्वत्र लभ्यते तत्। अतः प्रतियोगिना सह अभावस्य सर्वदा विरोधः वर्तते। विरोधिता नियामकसम्बन्धः तादात्म्यसम्बन्धः भवति। उभयभेदस्य प्रतियोगी उभयमपि भवति। तत्र तादात्म्यसम्बन्धेन कुत्रापि नास्ति। अतः उभयभेदं घटे पटे एव न अतिरिक्त सर्वस्मिन्नपि वर्तते। अतः उभयभेदः केवलान्वयी इत्युक्तम्। द्रव्यकर्मभिन्नत्वं द्रव्येपि कर्मण्यपि अतः अतिव्याप्तिः। अतः अत्र भेदद्वयं प्रदर्शितम्। एवं भेदद्वयं स्वीकारयतु तत्र अतिव्याप्तिः एवं वारितं भवति। तादृशलक्षणात् लघुभूतलक्षणं गुणत्वजातिमान् वा गुणत्वजातिमत्वम् इत्युक्ते अत्रापि समवायेन गुणत्वजातिमत्वं वक्तव्यं भवति। अन्यथा कालिकसम्बन्धे अतिव्याप्तिः भवत्येव। अतः तदा वक्तव्यम् अस्ति। यदि चतुर्विंशतिगुणाः इति उक्तं खलु।
तदा लघुत्वं मृदुत्वं कठिनत्वम् एतादीनामपि विद्यमानत्वात् कथं 24 इति चेत् पूर्वपक्षः वदति 24 तु भवद्भिः उक्तं किन्तु लघुत्वम् अस्ति मृदुत्वम् अस्ति कठिनत्वम् अस्ति तेषां का गतिः इत्युक्ते सिद्धान्तवादी वदति न लघुत्वस्य गुरुत्वाभावरूपत्वात् लघुत्वम् इत्युक्ते गुरुत्वस्य अभावः एव गुरुत्वम् अस्माकं गुणेषु वर्तते एव तदैव मृदुत्वं मृदुत्वकठिनत्वयोः अवयवसंयोगविशेषरूपत्वात् इत्युक्ते लघुत्वम् अवयव मृदुत्वं कठिनत्वम् अवयवसंयोगविशेषत्वं यदा नोदनः अभिगा एवमेव संयोगविशेषाः मृदुत्वकठिनत्वयोः अवयवसंयोगविशेषत्वात् कुत्र कुत्र कठिनत्वमपि भवति कुत्र कुत्र मृदुत्वमपि भवति यदा पुष्पेषु कथं मृदुत्वं वर्तते वृक्षकाण्डेषु कदा कठिनत्वं वर्तते एतत् सर्वमपि अवयवसंयोगविशेषरूपत्वादेव भवति इति अतः तत्र अतिव्याप्तिः न भवति तत्र लघुत्वम् इति अन्यथा स्वीकरणीयं नास्ति गुरुत्वाभावमेव लघुत्वरूपेण स्वीक्रियते मृदुत्वं कठिनत्वमपि अन्यथा स्वीकर्तुं न शक्यते आवश्यकता नास्ति 24 गुणाः एव इति सिद्धम् इति तत्र उक्तम् आसीत् उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमनानि पञ्चकर्माणि इति उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमनानि पञ्चकर्माणि अर्थसङ्ग्रहमूले पठितुमेव अस्ति दीपिकायां वर्तते कर्म विभजते अत्रापि विभागः यदा अस्माभिः पदार्थद्रव्येषु उक्तं तद्वदेव तद्वदेव अत्रापि संख्याकं पञ्चसंख्याकं वर्तते खलु अन्यतमत्वम् इति वक्तुमेव अपेक्षाबुद्धिकारणादेव वर्तते इति वक्तुं शक्यते अस्माभिः अत्र कर्मत्वं उत्क्षेपणादि पञ्च अन्यतमत्वव्याप्यम् इत्येव उक्तं तदा पञ्चसंख्याकं अपेक्षाबुद्धिविशेषविषयत्वमेव भवति इति वयं वक्तुं शक्नुमः कर्म विभजते उत्क्षेपण इति संयोगभिन्नत्वे सति संयोग असमवायिकारणं कर्म इति प्रथमं लक्षणं संयोगभिन्नत्वे सति संयोग असमवायिकारणं कर्म संयोग इत्युक्ते असमवायिकारणं संयोगेपि वर्तते खलु इत्युक्ते संयोगे यदि हस्तसंयोगः भवति इत्युक्ते हस्ते समवायिकारणं वर्तते हस्तयोर्मध्ये उत्पन्नः क्रिया वर्तते खलु कर्म तत्र असमवायिकारणत्वं भवति अतः संयोगः इत्युक्ते तत्र संयोग असमवायिकारणत्वं संयोगे अपि वर्तते तदर्थं तद्वारणार्थमेव अत्र संयोगभिन्नत्वम् इति उक्तं संयोगभिन्नत्वे सति इति प्रथमपदस्य आवश्यकता एतदर्थमेव संयोग असमवायिकारणं कर्म असमवायिकारणम् इदानीमेव दृष्टं यदा हस्तयोः संयोगः भवति चेत् तत्र यत् क्रिया वर्तते तदेव असमवायिकारणं भवति तदेव क्रियाकर्म इति उच्यते इति तत्र संयोगभिन्नत्वे सति संयोग असमवायिकारणत्वम् कर्मत्वजातिमध्वा इति तत्र कर्मणः लक्षणं लघुभूतं लक्षणम् उक्तं तदा ननु भ्रमणादेरपि अतिरिक्तस्य कर्मणः सत्त्वात् पञ्च इति अनुपपन्नम् इति चेत् पूर्वपक्षी वदति भ्रमणादिकम् अत्र भवता तु पञ्चकर्माणि एव उक्तं किन्तु भ्रमणं रेचनं स्यन्दनम् एतादि अतिरिक्तकर्मणः अपि सत्त्वात् पञ्च इति भवान् कथं वदति तत् कथम् उपपन्नम् इति वदति इति चेत् न तदा सिद्धान्तवादी वदति तावत् नास्ति भ्रमणादीनामपि गमने एव अन्तर्भावः गमनकर्मणि एव सर्वम् अन्तर्भावात् न पञ्चत्वविरोधः इत्युक्तम् इदानीं सामान्यलक्षणम् अस्माकं स्वीक्रियते सामान्यलक्षणं किं भवति नित्यत्वे सति अनेकसंवेदत्वम् इति केवलनित्यत्वकथने नित्यपदार्थेषु आकाशादिषु अतिव्याप्तिः स्यात् अतः केवलनित्यत्वेन
लक्षणं न भवितुमर्हति। नित्यत्वे सति अनेकसमवेतत्वमपि तत्र स्वीकरणीयं भवति। अनेकसमवेतत्वम् इत्येव वदामः चेत् किं भवति? अनेकसमवेतत्वं घटः कपालेषु समवायतन कपालयोः कपालद्वयं वर्तते खलु, तत्र समवेतः भवति। तदेव संयोगादिषु अपि, यतः संयोगमपि गुणः गुणगुणिनोः समवायः वर्तते खलु, तत्रापि समवायः वर्तते इति कारणात् घटादिषु संयोगादिषु अतिव्याप्तिः भवति। अनेकसमवेतत्वम् एव केवलकथनीयम्। अत एव नित्यत्वमपि तत्र वक्तव्यं भवति। संयोगेषु घटादिषु नित्यत्वं नास्ति इति कारणात् तत्रापि अतिव्याप्तिः वारिता भवति सामान्यलक्षणे। तदेव सामान्यलक्षणं निस्सामान्यत्वे सति विशेष अन्यत्वे सति समवेतत्वम् इत्यपि लक्षणम् अस्माभिः दृष्टमेव न्यायबोधिन्या। निस्सामान्यम् इत्युक्ते सामान्यरहितं केवलं समवेतत्वम् इति वदामः चेत् विशेषे अतिव्याप्तिः स्यात्। यतः विशेषे नित्यद्रव्येषु तत्र समवायेन वर्तते इति कथनात्, अतः विशेष अन्यत्वे इति वदामः। केवलं विशेष अन्यत्वे यदि वदामः, समवेतत्वं न वदामः, तदा घटसंयोगेषु अतिव्याप्तिः, अतः निस्सामान्यत्वमपि वक्तव्यं भवति। यदि समवेतत्वम् इति नास्ति चेत् समवाये अभावे अतिव्याप्तिः स्यात्। अतः समवेतत्वम् इति धर्ममपि तत्र आवश्यकं। विशेष अन्यत्वं नास्ति चेत् तत्र विशेषे अतिव्याप्तिः भवति। अतः तदपि वक्तव्यम् इत्येव अस्माभिः दृष्टमेव अस्ति सामान्यलक्षणं। तादृशसामान्यं परम् अपरं चेत् द्विविधं सामान्यम् इत्युच्यते। तदा परम् इत्युक्ते अधिकदेशवृत्तिः, परसामान्यम् अपरसामान्यम् इत्यर्थः। परत्वं च अधिकदेशवृत्तित्वम्, अपरत्वं न्यूनदेशवृत्तित्वम्। अपरम् इत्युक्ते न्यूनदेशवृत्तिः। सामान्यादिचतुष्टये इत्युक्ते सामान्यविशेषसमवाय अभावेषु जातिः वर्तते वा इत्युक्ते न वर्तते। अतः परम् अपरत्वं तत्तु सम्बन्ध पदार्थस्वरूपं सावधिकं वर्तते। एकः अवधिपर्यन्तं वर्तते। अत एव एका जातिः एकस्याः जातेः अपेक्षया परा अपरा जातिः इति भवितुम् अर्हति। अत एव परम् अपरं चेत् द्विविधं सामान्यम् इति उक्तम्। एकात् अधिकं परत्वम् अपरत्वं च एकस्मिन् जातौ न भवति। अत्र व्याप्यव्यापकत्वस्य चर्चा एव न भवति। केवलं न्यूनदेशवृत्तित्वं वा अधिकदेशवृत्तित्वं वा, तदेव उक्तं। परत्वं च अधिकदेशवृत्तित्वं भवति इति, अपरत्वं च न्यूनदेशवृत्तित्वं भवति इति उक्तं। तदा अन्यदा अत्र स्वापेक्षया व्याप्यत्वं व्यापकत्वम् इति व्यवहारं कदापि न भवति। अतः परत्वापरत्वे विभिन्न पदार्थनिरूपिताः एव भवन्ति इति सामान्ये परम् अपरं च। परत्वम् अधिकदेशवृत्तिः यत्र वर्तते तत् सामान्यपरम् इति तत्र वर्तते परसामान्यम् इति। तदेव यत्र न्यूनदेशवृत्तित्वं वर्तते तत्र अपरसामान्यम् इति वयं वदामः। सामान्यं विभजते परमिति। परम् अधिकदेशवृत्ति, अपरं न्यूनदेशवृत्ति। सामान्यादिचतुष्टये जातिः नास्ति इति अस्माभिः दृष्टमेव। सामान्यविशेषसमवाय अभावेषु जातिः नास्ति इत्येव। यतः द्रव्यगुणकर्मसु एव तत्र वर्तते जातिः इति अस्माभिः दृष्टमेव खलु। नमः सर्वेभ्यः। सर्वे सन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।